बाह्य प्रमेयाणाम। हाँ हाँ। बाह्य बाह्य पदस्य जन्मज्जनम अंतः अंतः पदे बाह्य बाह्य पदमज्जनम यत यत् बाह्य बाह्य पदस्य जन्मज्जनम प्रमेयाणाम प्रमाण पदे मज्जनम मज्जनम प्रमेयाणां प्रमाणानाम। प्रमेयाणां जी। प्रमाण हाँ। प्रमाणानां प्रमेयाणाम प्रमाण पदे। अग्रे श्लोको उत्तरार्धं पठ्यताम्। जी ध्वनि नारसं पद इदानीं पठामि। प्रमेयाणां प्रमाणपदे ध्वनिः नारसं पद किमपि न आयाति। नेट् इत्यस्य क्वचित् बाधः अस्ति। सतीश जी 2-4 पेज करके स्वामी जी को हम व्हाट्सएप कर दें क्या? सतीश जी तो है नहीं अब। सतीश जी भी कट गए। हाँ स्वामी जी भी कट गए। ओ दित्तू इधर आ तो। ये तेरे को ये पुस्तक आती है, इस पे दिखाना है, इस पे ये दिखाई जा सकती है पुस्तक? हैं? नहीं कर, तेरे को नहीं आता? अच्छा अच्छा चल। हैं? तो नेट तो है इसमें, स्पीड वाला चाहिए। अच्छा अन्तः अन्तः पदे बाहि बाहि पदमज्जनं यत् बाहि बाहि पदस्य आगता स्वयंपदा। हाँ हाँ हाँ, हम चरणा। स्वयंपदा प्रणवः। हाँ किञ्चित् नेट न आया। यावत् अच्छा एकक्षणं यावत् प्रतीक्ष्य। जी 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 स्वयंपदा। पञ्चमः तुरीयखण्डः। तुरीयखण्डस्य जी कः तृतीयः वाक्यः? नहीं नहीं पंचम खंडस्य द्वितीयं पद्यम। पंचम खंडस्य द्वितीयं पद्यम्। द्वितीयं सूत्रं हाँ सूत्रं द्वितीयं। हाँ सूत्रं सूत्रम। वृत्तिकारेण जी जी सूत्र। वृत्तिकारेण एतेषां सूत्रम् इति अभिधानम्। अच्छा सूत्रम सूत्रम इति। यद्यपि अल्पाक्षरं तु नास्ति, सम्पूर्णं श्लोकं वर्तते। जी जी सम्पूर्णं श्लोकः वर्तते। सारवद्दृष्टतो जी जी। संहितम् विद्या एव जी। ईशो हि
अस्मात् पूर्वोत्तरे श्लोके सूत्रे शुद्धविद्यायाः वर्णनम् आसीत्। ईशो हि विश्वमयतेन कृतात्मानो जागृत शिवस्य पशुजागरचक्रलग्नम्। पशोः जागरचक्रे शिवस्य जागृत लग्नम् अर्थात् तस्मिन् सम्पृक्तम्। न श्रूयते स्वामिपाद किमपि न श्रूयते। न श्रूयते स्वामिपाद। इदानीं श्रूयते न वा? इदानीं कश्चित् ध्वनिः वर्तते। इदानीं बाह्यवाह्य अस्मात् पूर्वे नेट्टस्य समस्या वर्तते, ध्वनि सम्यक् न आयाति। कथमपि न आयाति। स्वामिपदानां म्यूट् जातम् इति। स्वामिपदा भवतां म्यूट् अस्ति। तो कट ही गई। हाँ, कट गए। इंटरनेट बिल्कुल भी नहीं है वहाँ मेरे ख्याल से, आज तो बिल्कुल ही नहीं है। वहाँ असल में क्या है तो आगे पीछे जो बहुत बड़ा सेंटर है ना, तो वो नेट खींचता है। और दूसरी बात थोड़ा बंद भी है वहाँ कमरे में। बाहर कुछ काम भी होता है। आगता पदे विपरीतमेतत्। यद् बाह्यपदस्य जागृतावस्थायाः अन्तरन्तः पदे यद् मज्जनं प्रविलापनं भवति तत् चित् पदे भवति। बाह्यपदे चैत्यम्, अन्तःपदे चिति। चैत्य प्रविल्चिति चैत्य प्रविलापनं भवति
चित्पदे जड़पदे विपरीतमेतत् विपरीत जड़पदे अंतरंत पदस्य बाह्य शुद्ध विद्या। इदानीं यतो हि तुरीयखण्डः चलति, तुरीयखण्डस्य ऊष्माण सम्बन्धात् तुरीयखण्डेषु श इति एतेषां सम्बन्धः क्रियते अनेन स्वतन्त्रानन्दनाथेन। अक्षात्मवेद्यमिहि स हि शुद्ध विद्या। अक्षाणाम् इंद्रियाणां यत् वेद्यम् अर्थात विषयेन्द्रिय सन्निकर्षजन्य प्रतीतिः तत् शः इति शुद्ध विद्यायाः निदानं, शुद्ध विद्यायाः प्रतीकं शकारेण शुद्ध विद्या निर्दिश्यते। देहा विभिन्न करणेन्द्रियमीश्वरः शः। तालेन मूर्धन्येन शुद्ध विद्या, तालव्येन देहादि अविभिन्न विभिन्न करण इंद्रिय यत्र देहादि करणेन्द्रियाणां गोचराणाम् ऐकलोल्यं भवति, तत्तु भेदः न भवति। तादृशी विश्वात्मकस्य परमेश्वरस्य स्थितिः शकारेण तालव्येन निर्दिष्टा। टीकाम् अध्यक्षामः। एवं प्रमाणपदे किञ्चित् पठ्यताम्। एवं प्रमाणपदे सूत्रस्य अर्थः स्पष्टं जातम्? यथा स्वराणां सुषुप्ति संबंधः वर्तते अकारादि अहकारान्तानां, तद्वत् द्वितीय अवस्था इति अकार शकाराभ्यां निर्दिश्यते। तो शुद्ध विद्यावस्था भवति शकारः, ईश्वरावस्था भवति शकारः। बीजात्मकविद्यावस्था सा भवति शकारः। तस्य अन्तर्मुखतया यदानीं विषयेन्द्रिय सन्निकर्षजन्या प्रतीतिः एकाकारताम् आप्नोति अन्तर्मुखतया ईश्वरदशायाम्। ईश्वरः विश्वकायः आगमिकानां मते। तादृशी सा अवस्था, तस्याः अवस्थायाः प्रतिपादनं शकारेण तालव्येन शकारेण एतु अस्माभिः पठितमासीत्। मूर्धन्य शकारेण तालव्येन मूर्धन्येन मूर्धन्य शुद्ध विद्या ईश्वर पदयोः तत्तत् संबंधं अनुद्य इदानीं यद्बाह्येति अन्तरन्तः पदे बाह्यपदमज्जनं यत् बाह्यपदस्य यन्मज्जनं प्रमेयाणां प्रमाणपदे मज्जनं प्रमाणानां प्रमात्रपदे यन्मज्जनं भवति। मज्जनं निमज्जनं प्रविलापनं। चित्पदे तच्चित्पदे चिद्व्याप्तिपदे भवति इति शेषः। तस्य तत् मज्जनं क्व भवति? चित्पदे। यच्चिदा चिद्व्याप्तिपदे भवति इति शेषः। जड़पदे चैत्यव्याप्तिपदे तद् विपरीतम् अर्थात् चैत्यव्याप्तिपदे एतद् विपरीतं भवति। अन्तरन्तः पदस्य बहिर्परे मज्जनं भवति। स्पष्टम्? जी। इह शुद्ध विद्या ईश्वर सदाशिव शक्त्या हवयस्य प्रमातृचतुष्टयस्य
साधारण पदे शवर्गे जी अक्षात्म इंद्रिय प्रकाशात्मैक्य इंद्रिय प्रकाशे लब्धायिकात्म्यमित्यर्थः प्रमेय वेद्यम प्रमेय जातम शः शवर्गः इत्यर्थः शवर्ण इत्यर्थः शवर्ण वेदितव्यः प्रमाण लब्धैक्यात्म ये अंतः अंतः और बहिर्बहिः पदम निमज्जनम इति स्पष्टम स्पष्टतया अधिगम्यते। जी जी प्रमाण लब्ध ऐकात्म्य प्रमेय स्थानीयः शवर्ण इत्यर्थः। यद्यपि चवर्ग यकार संकोच त्यागात्मनः शकारस्य शब्दादिमात्र वेद्यस्थानीयत्व युक्तम तथापि सर्ववेद्योपलक्षणत्वेन चित्पदे अहंकारे कवर्गलकारयोर्मज्जनात् बहिरवभासन अव्यभासमान चवर्ग यकारयोः रूपभेद शकारोऽपि चवर्ग इत्यस्य रूपभेद शकारोऽपि सर्वप्रमेयोपलक्षण इति वेदितव्यम्। चकार शकार संकोच त्यागात्मनः शकारस्य ये स्तोश्चुनाश्चुः संभवतया अस्य अत्र संकेतः भवति। सकार तकार वर्ग सकार सकार तकारयोः चवर्गे परे हाँ चवर्गे पड़े चवर्गे परे यद्यपि चवर्गे सकारी चवर्गे तालुके चवर्ग सकार चवर्ग यकार संकोचित्यागात्मनः शकारस्य यकारः ये पुरा अस्य प्रसंगः आगतः संकोचेन चकार चवर्गस्य यकारः संकोचः और शकारस्य शब्दात् आत्म तत् संकोच त्यागात्मनः चवर्गस्य यः संकोचः तस्य त्यागः भवति शकारे तादृशे शकारे शब्दादिमात्र वेद्यस्थानीयत्वं युक्तम् अपि सर्वप्रमेयोपलक्षणत्वेन चित्पदे अहंकारे ककारलकारयोर्मज्जनात् भासन चवर्ग यकारयोः रूपभेद शकारोऽपि सर्वप्रमेयोपलक्षण इति वेदितव्यम्। किञ्चिदस्य गहनतया अस्य विचारः अपेक्षते। शब्दादिमात्रवेद तथापि सर्वप्रमेयोपलक्षणत्वेन चित्पदे अहंकारे कवर्ग लकारयोः अत्र यर ल व श स इत्यत्र अंतःकरण प्रकृति पुरुष अंतःकरण मनोबुद्धि अहंकार प्रकृति पुरुषः अंतःकरण प्रकृति इत्येतेषाम् अस्माभिः स्वप्नखण्डे अधीतम्। तत्रैव यस्य चकारस्य संकोच प्रसंगः आसीत्। चित्पदे अहंकारे कवर्गलकारयोः मज्जनात् ये बहिर्बहिर्मज्जनम् अन्तरन्तः मज्जनम् इति प्रक्रियायां बहिर्भवति स्पर्शे कवर्गे स्पर्श यत् जागृत अवस्था निदानं कवर्गः यरलवा इति स्थाने एतेषां स्पर्शने अन्तस्थस्थानीयः स्वप्नावस्थायाः यत्र मज्जनं भवति बहिरवभासमानश्चवर्ग यकारयोः बहिः इति पदे चवर्गः यकारस्य भवति रूपभेद तेषां रूपभेद एव शकारः तस्यापि सर्वप्रमेय लक्षण इति वेदितव्यम्। स यदि शकारः शुद्ध विद्या प्रमाता प्रमात्र प्रमाण प्रमेय रूपेण पदत्रयेण निष्पाद्य स्वरूपस्य प्रमातुः कथं प्रमेय मात्र प्रतिपादके शकारे स्वरूपोत्पत्तिः इत्यत्र उच्यते। यदि कश्चित् अत्र
शंकां उत्थापयति। प्रमात्र प्रमाण प्रमेय रूपेण पदत्रयेण निष्पाद्य पदत्रयेण निष्पाद्य स्वरूपस्य प्रमातुः कथं प्रमेय मात्र प्रतिपादके शकारे शकारः प्रमेय मात्र प्रतिपादकः अतएव यत् रूपं प्रमात्र प्रमाण प्रमेयति त्रिपुट्या यत् रूपं निष्पद्यते तो तस्य प्रमातुः प्रमेय मात्र प्रतिपादके शकारे स्वरूपोत्पत्तिः कथम इति वीप्सायाम् इति शंकाम् उत्थाप्य इदानीं समाधीयते अग्रिमे सूत्रे वर्ण चतुष्टयात्मकः सर्वोऽपि शवर्गः। शवर्गः नाम ऊष्माणः। शवर्गः ऊष्माणः सन्ति। ऊष्माणः इति सलूष्माणः। शवर्गः एतेषामेव अवर्ग इति पदे निर्दिष्टः भवति। शुद्ध विद्यादि प्रमात्र चतुष्टयस्य साधारण षत्वरूपम् अग्रे पठ्यतां। साधारण पदे प्रत्येकं स्वरूपं भवति तथापि शुद्ध विद्यादीनां चतुर्णां प्रमात्रीणां सकारादयः चत्वारो वर्णाः एकैकस्य एकैक एव स्वरूप सिद्ध हेतुभूतस्य विशेषस्य प्रतिपादकः इत्युपचारात् तत्तदैकैकवर्णरूपता तेषाम्। तथा ही कथम वेग वर्ण रूपताम जी तथा ही शुद्ध विद्या परमातुः इंद्रियैकात्मवेद्यत्वं स्वस्वरूप सिद्ध हेतु विशेषः तस्यैन्द्रियैकात्मत्वे प्रतिपादक शकारादयः चत्वारो वर्णा एकैकस्य एकैकस्वरूप सिद्धि हेतुभूतस्य विशेषस्य प्रतिपादकः शुद्ध विद्यादीनां शुद्ध विद्यानां शुद्ध विद्याया शकारः ईश्वरस्य शकारः तालव्यः और शुद्ध विद्यायाः ईश्वरस्य शकारः हकारः भवति सदाशिवस्य और क्षकारः भवति शक्तेः। क्वचित् लकारस्मिन् मातृकाचक्र विवेके लकारः डकारः इत्यस्यापि समावेशः। तो तेन तया रीत्या लकारः भवति शक्तिः क्षकारः भवति शिवः। और यदि चत्वारो वर्णाः शकारः शुद्ध विद्या शकारः ईश्वरः हकारः शक्तिः हकारः सदाशिवः ढकारः शक्तिः। यतो अत्र शक्ति प्राधान्येनैव विवेचनं क्रियते अतएव चत्वारो वर्णाः। जी एतावता अधिगतम्। जी जी तथा ही शुद्ध विद्या प्रमातुरिन्द्रियैकात्म्य वेद्यत्वं स्वरूप सिद्धि हेतु विशेषः। शुद्ध विद्या प्रमातुः इंद्रियैकात्म्य वेद्यत्वम् इंद्रियेण एकात्मतां आपन्नः तदनन्तरं वेद्यत्वम् अर्थात इंद्रिय गोचरत्वं नास्ति इंद्रिय विषयत्वं नास्ति इंद्रियाणाम् ऐकात्म्यं यत्र इंद्रियाणां सर्वेषां स्वे तत्तत् कर्णेभ्यः संहृत्य उपसंहृत्य इंद्रियाणि यदानीं मनादो मनादि परदरे एकाकारताम् आप्नुवन्ति
तत्र तस्य वेद्यत् शुद्ध विद्यायाः भवति। अतस्तस्येन्द्रिय इंद्रिय ऐकात्म्य वेद्य प्रतिपादक दशकार प्रतिपादक शकार रूपत्वम्। अतएव इंद्रियैकात्म्य इंद्रियेभ्य ऐकात्म्य वेद्य प्रतिपादकत्वात् शकारः तस्य रूपत्वम् कस्य शुद्ध विद्यायाः। जी जी। ईश्वरस्य प्रमातुर्देहा विभिन्न कार्य वेद्यैकात्म्य कर्मेन्द्रियत्वं स्वरूप सिद्धि हेतु विशेषः। अतः इंद्रिय ईश्वरस्य शुद्ध विद्यातः किंचित अंतरंगः भवति ईश्वरः। तस्मिन् दशायाम् ईश्वर दशायां प्रमाता देह अविभिन्न कार्य वेद्यैकात्म्य कर्मेन्द्रियत्वम्। ईश्वरः भवति विश्वकायः। पुरा प्रथमे सूत्रे अस्य व्याख्यायां प्रोक्तं विश्वकायः परमेश्वरः इंद्र प्रमातुः देहे देह अविभिन्न देह तादात्म्यापन्नः कार्येण यत् वेद्यं कर्मेन्द्रियाणि तेषां स्वरूप सिद्धि हेतुः विशेषः भवति शकारः अर्थात् मूर्धन्यः तालव्यः शकारः। अतः तस्य तादृक् कर्मेन्द्रिय प्रतिपादक शकार रूपत्वं कस्य ईश्वरस्य। एतदेवाः देह अविभिन्न कर्णेन्द्रियमीश्वरः श इति। अतः सदाशिवशक्ति प्रमात्र स्वरूपम् एतावता स्पष्टं जातम्। जी जी। अत्र यत् भवति नैरुक्तिकम् अस्य नैरुक्तिकी व्युत्पत्तिर्भवति। नैरुक्तिकी नाम शब्दशास्त्र रीत्या यथा अस्माभिः प्रोक्तम् अत्र स्तोष्टुनाष्टुनो इति सूत्रानुसारी कश्चित् सकार चकार वर्गस्य अस्मिन् सकारे चकार इत्यस्य संकोचः यकारः भवति तदत्र यथावत् न भवति। किन्तु गुरुक्रमात् गुरुणा शकारः एवं कथं भवति, शकारः शुद्ध विद्या कथं भवति और तालव्यः शकारः ईश्वरः कथं भवति तस्य यादृशः समाधानं कृतं तदनुरूपम् एव ऊहनीयं भवति। इदानीं सन्ति किं अन्ये दिवाकर महोदय? जी दिवाकर सन्ति, अहमस्मि दिवाकर महोदय सन्ति। अतः सदाशिवशक्ति प्रमात्र स्वरूपं वर्णद्वयम् आह। शुद्ध विद्या ईश्वरयोः वर्णनं कृते सति इदानीं शुद्ध विद्या एतदेवाः शुद्ध विद्याया इदानीम् ईश्वर सदाशिव शक्ति प्रमात्र चक्रं प्रमात्र रूपं वर्णद्वयम् अर्थात् ढकार हकारयोः यद्वा हकार क्षकारयोर्वर्णनं भवति ज्ञानेन्द्रियाणि इति। सदाशिवस्य प्रमातुः आत्मविभिन्न स्वात्मीकृत ज्ञेयवेद्य ज्ञानेन्द्रियत्वं स्वरूपसिद्धि हेतु विशेषः। अतस्तस्य तादृगेन्द्रिय प्रतिपादक सकार रूपत्वम्। एतावता इदानीं सदाशिवः सकारः कथं भवति इति सकार हकार सकार सदाशिवः भवति सकारः, शक्तिः भवति हकारः, शिवः भवति शकारः। अच्छा। सकारः दन्ती सकारः। एतदाह आत्मनैक्यच्च सकारः कथं भवति इत्यस्य अत्र निरूपणं क्रियते। सदाशिवस्य प्रमातुः आत्मा विभिन्न स्वात्मीकृत ज्ञेय वेद्य ज्ञानेन्द्रियत्वम्। तत्र ज्ञानेन्द्रियत्वं कीदृशं ज्ञानेन्द्रियत्वं यत् यस्मिन् ज्ञेय वेद्यं वेद्यजातं स्वात्मीकृतं स्यात् तादृशं ज्ञानेन्द्रियत्वं स्वरूपसिद्धि हेतुर्विशेषः। अतः तस्य तादृज्ञानेन्द्रिय प्रतिपादक सकार रूपत्वम्। सकाराक्षरेण ज्ञानेन्द्रियाणां अविभिन्न स्वात्मीकृत ज्ञेय वेद्य ज्ञानेन्द्रियत्वं
सकारेण प्रतिपाद्यते। एतदाह आत्मनैक्ये आत्मना तादात्म्ये सति तादृशं ज्ञानेन्द्रियम्। ज्ञानेन्द्रियं सहि सदा शिव आत्मनैक्ये। ज्ञानेन्द्रियं सहि सदा शिव आत्मनैक्ये। स्वात्मा स्वविश्रममयो इतीह शक्तिः। स्वात्मा स्वविश्रममयो इतीह शक्तिः। एतत्तुरीयपदमङ्गचतुष्टयाढ्यम्। एतत्तुरीयपदमङ्गचतुष्टयाढ्यम्। बाह्यान्तरालपदयोः श्रितरूपसाम्यम्। बाह्यान्तरालपदयोः श्रितरूपसाम्यम्। सदाशिवः ज्ञानेन्द्रियाणि यदानीं तत्तत् इन्द्रियाणां विषयः यदा किं तत्र वर्तते अस्मिन् नैषधीये नेत्राणि वैदर्वसुता सखीनां विमुक्त तत्तद्विषयग्रहाणि प्रापुस्तमेकं निरुपाख्यरूपं ब्रह्मैव चेतांसि यतप्रधानम्। तद्वत् ज्ञानेन्द्रियाणि तत्तत् रूप तत्तत् विषयाग्रहं प्रमुच्य यदानीं स्वात्मना ऐक्ये भजन स्वात्मना सदाशिव आत्मन ऐक्ये स्वविश्रममयः यदानीं भवन्ति तदानीं हकार अग्रिमः जातः देहे सह ज्ञानेन्द्रियं सहि सदाशिव आत्मनैक्ये। ज्ञानेन्द्रियम् इति अनेन श्रोतृत्वचक्षुरसना घ्राण इत्यादि उपलक्षणं नास्ति। एकलोलतां ज्ञप्तिमात्रं पर्यवसिताः ज्ञानेन्द्रियं तर्ह्येव एकवचननिर्देशं वर्तते। स अर्थात सकाराक्षर ही सदाशिवः आत्मनैक्ये। सदाशिव दशायां चैत्यं स्वल्पम् अवशिष्यते न वा अवशिष्यते और चिन्मात्रतया अवस्थानं भवति। समुद्धृत तुलापुटन्यायेन भवति। अहंता इदन्तयोः समानावस्था भवति ईश्वरदशायां। सदाशिवदशायां भवति अहंतायाः उद्रेकः इदन्तायाः न्यूनता। तो तत्सर्वं सकाराक्षरेण निरूप्यते। स्वात्मा स्वविश्रममयो इतीह शक्तिः। शक्ति तत्वं हकारेण निर्दिश्यते। कथं यथा हि स्वात्मा आत्मनैक्ये ऐक्यभावम् आत्मना ऐक्यभावं प्राप्तः अर्थात शिवेन अविनाभावमापन्नाः स्वविश्रममयः यत्र स्वमहिम्नि एव स्वसंविदाकारतया अवस्थानं भवति तस्मिन् सा शक्तिः हकार इति वर्णेन निर्दिश्यते। अतो हि ये हकार सकार हकार प्रसंगः आगतः। इह सवर्णे शक्तिः शक्ति नाम प्रमाता अपरिचिन्न विश्रांतिमय देहत्व सामरस्य लक्षण स्वरूपं शक्तेः स्वरूप सिद्धि हेतुर्विशेषः। हकारेण हकार वर्णः शब्दे शक्तिः शक्ति नाम प्रमाता भवति। अपरिचिन्न विश्रांतिमय देहात्व सामरस्य लक्षण स्वरूपत्वं शक्तेः स्वरूप सिद्धि हेतुर्विशेषः। इदानीम् अपरिचिन्न विश्रांति शक्तीनां प्रमाता कथं भवति अग्रिमे वाक्ये तत् तत्समाप्यते। एवं शुद्ध विद्यादीनां साधारण पदे कः वर्गः शवर्गे इति अत्र कश्चित् व्यत्ययः वर्तते। वसर्गे इति
साधारण शब्दे इति पाठः समीचीनः। साधारण पदे शवर्गे तत् जी जी व्यत्यासः वशस्थाने शवर्ग इति सवर्गे इति तत्त्वत् सिद्धिः विषय शवर्गाख्यस्य शवर्गरूपस्य पदस्य जी अंतरंतः अंतस्थ संकुचित्यागरूपस्य उभयत्र रूपसाम्यं प्राग् उपदिष्टमेव प्रस्फुटति स्फुटप्रत्ययाय उद्घाटयति एतदिति। एतत् तुरीयपदमङ्गचतुष्टयाढ्यम् एतत् तुरीयपदमङ्गचतुष्टयाढ्यम् बाह्यन्तरालपदयोः श्रितरूपसाम्यम् बाह्यन्तरालपदयोः शितरूपसाम्यम् शवर्गेण तुरीयपदम् अंगचतुष्टयादं चतुः चतुष्टय अंगरूपम् भवति। एतत् तुरीयपदमङ्ग अंग नाम देव्याः उत्तमांगं देव तावत् तुरीयपदे निर्दिष्टम्। बाह्यान्तरालपदयोः श्रितरूपसाम्यं बाह्यपदेपि यतोहि तुरीयं त्रिषु सन्ततम् एकं सूत्रं वर्तते शिवसूत्रकारेण प्रोक्तं तुरीयं त्रिषु सन्ततम्। और अतः भगवती भी है स्मृत्यन्वयात् त्रिगुणवृत्ति दृगिन्द्रियेषः स्मृत्यन्वयात् यतोहि स्मृति तुरीयस्य अन्यासु वस्त्रिषु त्रिषु चतुर्थः तैलवदासीच्यम् एवं चतुर्थः तुरीयः त्रिषु आसीच्यम् अतः बहिर्पदेपि और अंतःपदेपि तुरीयं तुरीयावस्था व्याप्नोति। सहसा न जाने प्रबल श्लोक तृतीयः चतुर्थः तृतीयः स्वामी पद तृतीय चतुर्थः चरिष्यति इदानीं तृतीये वयं प्रवृत्ताः अंगपदेन देव्याः उत्तमांगम् इति एतत् तुरीयपदमङ्गचतुष्टयाढ्यं बाह्यन्तरालपदयोः श्रितसाम्यरूपम् बाह्यपदयोः अन्तःपदयोः साम्यरूपं श्रितं समानतया व्याप्नोति अधितिष्ठति इत्यस्य अन्वयः। व्याख्या पदं व्याख्या पठ्यते। प्रागुपदिष्टमेव अंगचतुष्टयाढ्यं महाभूतचतुष्टय गर्भिण्यः महापृथिव्याः प्रकृत्याः चित्पदे हकारे निमज्जनात् यत्र अंगचतुष्टयाढ्यम् एतत् तुरीयपदम् अभेद जागृत स्वप्न रूपम तुरीयपदम् बाह्यान्तरालपदयोः स्पर्शान्तः स्पर्श अंतस्थ प्रतिपाद्य जागृत स्वप्न पदयोः शतरूपसाम्यं चकार यकारस्यापि संकोच त्यागे शकार एव टवर्गस्य रेफस्य संकोच त्यागे शकार एव एवं अवशिष्टम उन्नेयम् अर्थात स्वयं ऊहनीयम्। सवर्ण शुद्ध विद्यादीनां प्रत्येक स्वर एव साधारणं पदम् इत्युक्तम् तदेव आह एतत् वेद्याधिदञ्चितचितिस्फुरण क्रमेण। अच्छा ये अस्य पूर्वश्लोक एतत् पदं पदमखण्डितमेव शुद्धम् एतत् पदमखण्डितमेव शुद्धम् शुद्ध विद्यादिकस्य खलु तत्त्वचतुष्टयस्य एतत् पदं नाम तुरीयं पदम् वेद्याद्युदञ्चितचितिस्फुरणक्रमेण
वेद्यादुदञ्चित क्रमेण वेद्यादुदञ्चित चिति स्फुरणक्रमेण तत्तद्दशावतरणं विबुधैर्विभाव्यम् तत्तद्दशावतरणं तत्तदशावतरणं विबुधैर्विभाव्यम्। विबुधैर्विभाव्यम्। एतत्पदम् अखण्डितम् एव शुद्धविद्यादिकस्य खलु तत्त्वचतुष्टयस्य। तत्त्वचतुष्टयस्य शुद्धविद्येश्वर सदाशिव शिवशक्ति इति चतुष्टयानां शुद्धविद्येश्वर सदाशिव शक्ति अत्र शक्तिपर्यन्तम् एव ऊहा क्रियते। अर्थात तत्त्वचतुष्टयस्य एतत् अखण्डितं पदम् एव शुद्धम्। शुद्धाध्वा इति पदेन पुरा एकवारम् अस्य उल्लेखः जातः। वेद्यादुदञ्चित स्फुरणक्रमेण अत्र चित्ती वेद्यादिः वेद्यादि उदञ्चित चितेः स्फुरणं वेद्यादि उदञ्चित चिति वेद्यादीनाम् अविभवपूर्वकं चितेः स्फुरणक्रमेण वेद्याः शुद्धविद्यादशायां स्वल्पं भवति। शुद्धविद्यादशायां स्वल्पं भवति और शुद्धविद्यादशायाम् ईश्वरदशायां समानं भवति। और किं तस्मिन् दशायां ईश्वरदशायां न्यूनं भवति, सदाशिवदशायां किमपि न भवति, स्वल्पं वा भवति। सदाशिवे स्वकलान्ते लीयते सचराचरं वैद्यं सम्पूर्णं प्रविलाप्यते। तत् चितेः तत्तत् स्फुरणम् उपरि अधिकमधिकं भवति। अस्य क्रमेण तत्तद्दशावतरणं विबुधैर्विभाव्यं। विद्वद्भिः ज्ञानिभिः ये दशायाः अवतरणम् इदानीं का दशा इति ध्यानादिप्रसङ्गे यद्वा विमर्शादिप्रसङ्गे एवमेव सदाशिवः रामस्वामी सन्ति। इदानीं ध्वनि किमपि मन्दं तदेव। सदाशिवः सदाशिवः। अच्छा, सदाशिवः स खलु बिन्दुमयस्तवर्ग तत्ते स्वराङ्गमयमान्तरमघा अयोग्यः ज्ञानक्रियेण तु शिवस्य सदा शिवे ऐसा अंतर्बहिष्यनेतांगी पदौ ध्वनि न आयाति। महाभूत चतुष्टय गर्भिण्या पृथिव्याः प्रकृत्याश्च चित्पदे आकाशे निमज्जनात् उभयत्र अंगचतुष्टयाढ्यम् एतत् तुरीयं पदं भवति। स्पर्शान्त बाह्यान्तरालपदयोः स्पर्शान्तस्थ प्रतिपाद्य जागृत स्वप्न पदयोः स्पर्श प्रतिपाद्य जागृत पदयोः अंतस्थ प्रतिपाद्य स्वप्न पदयोः श्रित रूप साम्यम् उभयत्र साम्यतया एव एतेषां स्थितिर्भवति। चवर्गस्य यकारस्यापि संकोचत्यागे षकार एव टवर्गस्य रेफस्य संकोचत्यागे षकार एव। चवर्गस्य यकारस्य संकोचत्यागे षकारः भवति। टवर्गस्य संकोचत्यागः नाम संकोचः नाम भविष्यति संवारः।
स्थानादितो स्थाने स्थानात् स्थान निर्देशः षकार एव टवर्गस्य रेफस्य संकोचित्यागे षकारः भवति एवम् अवशिष्टं मुन्दे श्रवणशुद्धविद्यादीनां प्रत्येकस्वर एव साधारणं पदम् इति उक्तम् तदेवाह एतदिति एतत् चवर्गरूपं पदम् अखण्डितमेव अविभक्तमेव शुद्धविद्यादिकस्य तत्त्वचतुष्टयस्य पदं प्रमाणप्रमेयाङ्गस्य प्रमातुर एकवर्णमात्रेण प्रतिपादत्वात् ये प्रमात यतो हि एकैवत्र चवर्गरूपं पदम् अत्र एकैनैव वर्णेन शवर्णस एक शकार स इति एकेनैव पदेन एकेनैव वर्णेन प्रमाण प्रमेय अंगस्य प्रमातुः एकवर्णमात्रेण प्रतिपादनं न सम्भवति तथापि एवमपि शुद्धविद्यादीनाम् एकैकवर्णव्यवहारोपचारे प्राक् प्रतिपादितोपपत्तिम् आसूत्रयति वेद्यादिति वेद्यादञ्चितचितिस्फुरणं चैत्यव्याप्त्यवसाने यदा तदुन्मेष प्रारंभः तदा अयं प्रारंभो वैद्यादिक एव भवति अनुभवः प्रमाणम् स्पष्टम् जी। तथा हि पाशवावसाने साधको गुरुवनुग्रह समुन् पाशवावसाने भवति मायायाः यदानीं शुद्धविद्यायां विलयः भवति यावत् माया तु साधारणं मायायाम् अवच्छिन्नस्य यथावत् किं पराञ्जिखानि वैतरणे स्वयंभू इति रीत्या सर्वे इन्द्रियाणां प्रवृत्तिर्भवति एव बहिर्मुखतया इदानीं गुरुवनुग्रहः समुन्मिषति विवेकदृष्टिः जागर्ति अर्थात् शुद्धविद्याया उदयः भवति शक्तिपादादिविधौ विवेकदृष्टिर्वेद्यमेव स्वात्मेन्द्रियप्रकाशे निमज्जयति तदानीं सा विवेकदृष्टिः वेद्यं स वेद्यं यत् पुरा वेद्यवेत्र विभागात्मकः प्रपञ्चः आसीत् इदं सम्पूर्णं वेद्यं स्वात्मेन्द्रियप्रकाशे निमज्जयति अर्थात् वेद्यजातं किमपि नावशिष्यते तत् तारतम्येन इति पुरा प्रोक्तं चित् स्फुरणता चितेः स्फुरता तारतम्येन प्रमेयस्य एवं प्रमाणनिमज्जनाभ्यासात् ये पुरा एकस्मिन्नेव वर्णे प्रमात्र प्रमाण शकार शकार सकार हकार क्षकार इति एकस्मिन्नेव प्रमात्र प्रमाण प्रमेय इति त्रितयानां निमज्जनं कथं शक्यते प्रतिपादनं कथं शक्यते तद्दुश्शक्यम् इति द्वीप्सायां ये अत्र हेतुः प्रस्तौति हेतुः दीयते यत् प्रमेयस्य तत्र यावत् मायातत्त्वं तावत्तु भवतूनाम् एवं प्रमात्र प्रमाण प्रमेय व्यवहारस्य एवं स्यात् किन्तु गुरुकृपया शक्तिपातेन उन्मिषत यदानीम् अन्तः परिस्पन्दः भवति शुद्धविद्यायाः तदानीं समस्त वेद्यजातं प्रमेयजातं प्रमाण निमज्जनाभ्यासात् आरूढ़ शुद्ध विद्या स्वभावाः तदनन्तरं स्वात्मीकृत प्रमेयं प्रमाणं प्रमात्रपदे निमज्जयितुम् उदयुञ्जानः शरीर रूपे तावत् प्रमात्र भागे स्वात्मीकृत कार्य प्रमेयं कर्मेन्द्रिय वर्ग रूपं प्रमाणं निमज्जयति अर्थात एवं भवति प्रमात्र प्रमाण प्रमेय व्यवहारस्य प्रमात्र पदे निमज्जनं कथं भवति तत् एवं भवति केवलं वर्णस्य उच्चारणे एव प्रमात्र प्रमाण प्रमेय इति त्रितयानां समावेशः न भवति किन्तु तत्र गुरुकृपायाः अनिवार्यता प्रतिपाद्यते शिवानन्दनाथेन अतः विश्वशरीरः सन् विश्वचेष्टकतया आविर्भूत सर्वकर्तृत्व शक्तिरारूढ़ेः ईश्वरता कक्ष्यः ततः परं स्वात्मीकृत ज्ञेय प्रमेयं ज्ञानेन्द्रिय प्रमाणात्म रूपे
प्रमातरि निमज्जयति। तो एवं यदि कर्मेन्द्रिय वर्ग रूपम प्रमेय जातम सर्वं स्वात्मीकृतं स्यात् प्रमाणे यद निमज्जति तदनन्तरं विश्व शरीरः अवशिष्यते। शिवसूत्रकार मते विश्वं शरीरं तस्य एवं विधस्य संपूर्णं विश्वजातं षट्त्रिंशत् तत्त्वात्मकं तस्य शरीरं भवति विश्वं। विश्वम् इति पदेन अत्र षट्त्रिंशत् तत्त्वात्मकत्वम् एव सर्वत्र अभिप्रेतं भवति। यद्वा किं नाम विश्वं नाम मातृकाक्षरात्मकत्वं, मातृकाक्षराणि तत्तत् प्रतिपाद्यानां तत्त्वानाम् एव विश्वम् इति पदेन निर्देशः भवति। विश्वचेष्टकतया स एवं भूतः यदानीं प्रमात्रभागे प्रमेय कर्मेन्द्रिय प्रमात्र प्रमाण प्रमेय त्रितयानां निमज्जनं भवति तदानीं विश्वशरीरः विश्वकायः भवति और विश्वचेष्टकतया विश्वस्फूर्जकत्वम् अपि भवति। विश्वः विश्वम् अस्य शरीरं भवति और विश्वस्य स्फूर्जकत्वं चेष्टकत्वम् अपि तस्य भवति। आविर्भूत अतएव भंग्या तस्य ईश्वरदशामापन्नस्य सर्वकर्तृत्व शक्ति आरूढ़े ईश्वरता कक्ष्यतः ईश्वरता कक्ष्य सर्वकर्तृत्वं तस्य जायते ईश्वरवत्। ततः परं स्वात्मीकृत ज्ञेय प्रमेयं ज्ञानेन्द्रिय प्रमाणात्मरूपे प्रमातरि निमज्जयति। एतावता विश्वशरीरः सर्वं ममायं विभवः इत्येवं परिजानता किमस्ति विश्वविकल्पे विश्वविकल्पानां प्रसरेऽपि महेशतः सर्वेषां तदानीम् अस्य सिद्धस्य सर्वं ममायं विभवः एवं विदः ऐश्वर्यं भवति। किन्तु अतः ज्ञानं क्रिया प्राग्भावेन ज्ञानं चानुसंदधानः ततः परं ज्ञानक्रिया एतावता ईश्वर संबंधी सर्वज्ञत्व सर्वकर्तृत्वम् एतावता मीमांसितम्। सर्वकर्तृत्वा शक्तिम् आरुह्य ईश्वर कक्षां प्रविशति। अतः विश्वात्मका सन् आविर्भूत दिवाकर जी रामसलाई जी सन्ति किम्? सन्ति। रामसलाई महाभागा सन्ति? सन्ति स्वामीजी। एनम पश्चात् ध्वनि सम्यक् न आयाति। ध्वनि न आयाति। सर्वकर्तृत्वं ईश्वरदशायां सकारेण ईश्वरदशायां सर्वकर्तृत्वं भवति शकारेण और तदनन्तरं ततोपि अन्तरङ्गः अन्तरतमः भवति। अतः विश्वात्मकः सन् यदानीं विश्वम् आत्मसात् करोति तदनन्तरं आविर्भूत सर्वज्ञत्व शक्तिरारूढ़ः सदाशिवकक्षः ज्ञानस्य प्राग्भावेन क्रिया प्राग्भावेन ज्ञानुसंदधानः ततः परं ज्ञानक्रिया सावरस्य भूमि परिचिन्न विश्रांतिमयीं इच्छाशक्तिं क्रियाशक्तिं आरोहति।
जी सदाशिवदशायां सर्वज्ञत्वं भवति, ईश्वरदशायां भवति सर्वकर्तृत्वं। तो ज्ञानस्य प्राग्भावेन क्रिया, क्रियाया प्राग्भावेन ज्ञानम्, एनम् उभयोः अन्योन्य संयोगम् अनुसन्धानः, ततः परं ज्ञानक्रिया सामरस्य भूमिः विश्रांतिमयीम् इच्छात्मिकां शक्तिक्रियाम् आरोहति इति प्रक्रिया वेद्याद्य उजञ्चिति स्फुरणक्रमेण, ये चितेः स्फुरणक्रमः एवं अत्र विभाव्यते। ज्ञान चिति स्फुरणं क्रियात्मिका भवति ईश्वरे, ज्ञानात्मिका भवति सदाशिवे। तो तत्पूर्वकं ज्ञानपूर्वकं भवति प्राग्भावेन, ज्ञानस्य प्राग्भावेन क्रिया, क्रियाया प्राग्भावेन इच्छा, एवं उभयात्मिका, उभयो ज्ञानक्रिया सामरस्य भूमिः भवति इच्छात्मिका विश्रांतिमयी इच्छात्मिका शक्तिः। स्पष्टं? जी किंचित क्लिष्टं वर्तते दिवाकर जी। क्लिष्टं वर्तते अपि, परन्तु स्पष्टं जातं। तुरीयदशायां शवर्गस्य श ह इति चतुष्टयेन ज्ञानेच्छा क्रियामयी शुद्ध विद्या ईश्वर सदाशिव शक्ति इति दशानां निरूपणं कथं भवति तत् अत्र मीमांसितं प्रतिपादितम् अनेन विदुषा। जी तत्तद्दशावतरणं विबुधैर्विभाव्यम्। तत्तद्दशा शुद्ध विद्या ईश्वर, शुद्ध विद्या ईश्वर सदाशिव शक्ति दशायां चितेः स्फुरणं, चितिस्फुरणस्य क्रमः कथं भवति इति एवं विभाव्य विबुधैः विद्वद्जनैः एवं भावना करणीयम्। उक्तमर्यादया वेद्यादिकं चित्प्रवहणे यं यं भागमधिकृत्य शुद्धविद्यादीनां स्वरूपलाभः तत्तद्भावरूप तत्तदावरणस्य तत्तत् प्रमात्र पदत्वम् औपचारिकम् इति भावः। अब उत्तरोत्तरं ये प्रमात्र प्रमेय व्यवस्था कथं भवति, यदानीं शुद्ध विद्यादीनां स्वरूपलाभः भवति तस्य अधस्तनीयाः दशायाः प्रमातृत्वं प्रमातृपदम् औपचारिकं भवति। तस्य अंतरंगे ईश्वरदशायां यदानीम् अस्य प्रवेशः भवति, ईश्वरदशाया उदयः भवति, तदानीं शुद्धविद्यायाः प्रमातृत्वम् औपचारिकं गौणम् इति यावत्। तदनन्तरम् अस्य दशायाः यदानीम् ईश्वरदशायाः भवति तदानीं सदाशिवदशायाः उदयः भवति, तदानीम् ईश्वरदशायाः प्रमातृत्वपदत्वं औपचारिकं भवति। एतावता चतुर्थं सूत्रं समाप्यते। सदाशिवः सकलु बिन्दुमयस्तवर्गः, सदाशिवः सकलु बिन्दुमयस्तवर्गः, तत्रेश्वराङ्गमयमान्तरधामयोग्यः, तत्रेश्वराङ्गमयमान्तरधामयोग्यः, ज्ञानक्रियेण सुशिवस्य सदाशिवेशा, ज्ञानक्रियेण शिवस्य सदाशिवेशा, अन्तर्बहिश्च नियताङ्गिपदौ क्रमेण, अन्तर्बहिश्च नियताङ्गिपदौ क्रमेण। सदाशिव खलु बिन्दुमयस्तवर्गः, सदाशिव अवस्था तवर्ग बिन्दुमयः भवति। तत्र ईश्वराङ्गमयमान्तरधामयुज्यं, सदाशिवः ईश्वरस्य अन्तरङ्गतमः भवति। ज्ञानक्रिये न तु शिवस्य सदाशिवेशौ, ज्ञान सदाशिवस्य ज्ञानं, क्रिया शक्तिः ईश्वरस्य, ये अंतर्बहिश्च नियतांगी पदौ क्रमेण, ये अंगी पद अंतर्बहि इति यत् क्रमः भवति अंतरंगता क्रमेण ज्ञानं क्रिया
न तु शिवस्य सदाशिवेश। सदाशिव और ईश्वर इत्यनुरूप तथा सदाशिवस्य ज्ञानशक्तिः ईश्वरस्य क्रियाशक्तिः तत्सर्वं अन्तर्बहिः अंगिपदक्रमेण एवं व्यवस्थित। यदा पुरा टीकाया ज्ञान प्राग्भवः ज्ञानवती क्रिया प्राग्भवः ज्ञानं भवति। अतएव येषाम् अन्तर्बहिर्भावः सदाशिवदशायान्तर्भावः ईश्वरदशायां किञ्चित् बहिर्भावः भवति। तो इतः परं स्वः अध्येष्यामः। जी स्वामी जी। स्तुमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरुचषां कदम्बमालां विप्राणां मापादतललम्बिनीम् उद्दामकाम परमार्थ सरोज चंड प्रणम बनते स्वामी जी। प्रणम। राम सवै महाभागस्य राम सही महाभागा इदानीं नास्ति। तेषां कक्षा भविष्यति। नहीं पंच अच्छा नहीं कक्षा अद्य नास्ति, परन्तु नेट् इत्यस्य अभावः तत्र जायते।